जय संस्कृत भाषा मगन ललित सुरस भाषा श्रवणीय अतीव मधुर विश्वेश्वाथा पात्र पठनी न च कठिना जय संस्कृत भाषा यत्र वयं गच्छामः मदनीया भाषा एषा मदनीया भाषा अस्माभिः करणीया अस्माभिः करणीया न तु केवल पूजा धन्यवाद राजश्री भगिनी राजश्री भगिनी जर्मनी देशे वसति नमस्ते मम नाम पृथ्वी अहम कुवैत देशे वसामि अहम एकादश कक्षायां पठामि नमो नमः मम नाम ईरा अहम यूएई देशे वसामि अहम प्रथम वर्ष बिरुद छात्रा अस्मि संस्कृत सभायाः द्वितीय आख्याने सर्वेषां स्वागतम् ईरा भगिनी भवती जानाति वा लोके किं किं प्रचलति आम अहम जानामि भारतस्य प्रधानमंत्री श्री नरेंद्र मोदी एकः किलोमीटर द्वयं दीर्घ सेतु उद्घाटितवान् एतेन सेतुना बिहार राज्यस्य रेल संयोजकता वर्धते अपि च भारतस्य पूर्व प्रदेशस्य संपर्क साध्यता वर्धते अग्रे अस्मिन् वर्षे भारतस्य अष्ट समुद्र तटाः ब्लू फ्लैग इको लेबल प्राप्तवन्तः ब्लू फ्लैग लेबल प्राप्ताः समुद्र तीराः स्वच्छ समुद्र तीराः इति विचिन्त्यते उत्तराखंड राज्यस्य मुख्यमन्त्रिणा श्री त्रिवेन्द्र सिंह रावत वर्येण प्रति जनपदं एकं संस्कृतं ग्रामं वर्धयामः इति एका उत्तमा पद्धतिः उद्घोषिता हरिद्वार नगरस्य संस्कृतं विहारतः कार्यकर्तारः प्रतिग्रामं प्रतिविद्यालयं गत्वा संस्कृतं पाठयिष्यन्ति वयं प्राथमिकस्तरे स्वस्य क्षेत्रे सप्ताहे एकघण्टा दास्यामः चेत् संस्कृतस्य प्रसारणं भवति वयं
संस्कृतं बालकान् पाठयामः चेत् अस्माकं भारतीय संस्कृतेः अपि रक्षणं भवति। US ओपन लानिका क्रीडा ऑगस्ट मासस्य 31 दिनांकतः सेप्टेम्बर मासस्य 13 दिनांक पर्यन्तं समानिता। अंतिम लानिका स्पर्धायां महिला विभागे जापान देशस्य नाओमी ओसाका, पुरुषाणां विभागे ऑस्ट्रिया देशस्य डोमिनिक थियेम च जयं प्राप्तवन्तौ। अक्टूबर मासस्य 14 दिनांके द्वितीय लेफ्टिनेंट अरुण खेतरपाल महोदयस्य 70वीं जयंती भविष्यति। महोदयस्य जन्म महाराष्ट्र राज्ये पुणे नगरे अभवत्। महोदय भारतीय सेनायाम अधिकारी आसीत्। 1971 तमे वर्षे 21 वयसि पाकिस्तान देशेन सह युद्धे स्वस्य प्रज्वलित टैंक न त्यक्त्वा सह स्वमात्रतां जीवत्यागं कृतवान्। महोदय परमवीर इति अत्युन्नत राष्ट्रीय पुरस्कारैः समादृतः। आवां विदेशे वसावः, इदानीं अस्मिन् मासतः भारतदेशे उत्सवाः कथं भवति? आम् आम्, तत्र किं प्रचलति जानीमः वा? अहं न जानामि, परन्तु भारतस्य भिन्नभिन्न प्रदेशेषु अस्माकं वार्ताकाराः तत्र किं किं प्रचलति इति अस्मान् बोधयन्ति। एताः वार्ताकनिकाः अग्रे भवन्ति। इदानीम् आरोग्यस्य प्रधानस्य विषये एकं लघुरूपकं पश्यामः। नमस्ते, आरोग्यं महाभाग्यम् इति विषये अस्माकं रूपकस्य नाम आरोग्यं सर्वधना प्रधानम्। एतस्मिन् रूपके त्रीणि पात्राणि सन्ति, एषा अम्बा, तस्याः पुत्रीद्वयं शारदा नन्दिनी च। द्वयोः चित्रीकरणं मया एव कृतं, पश्यन्तु आस्वदन्तु। एकस्मिन् दिने प्रातःकाले क्षीरं देहि अम्ब, विलम्बेन उत्थिता वा नन्दिनी? किम् अम्ब, नन्दिनी षड्वादने एव भ्रमणाय गता। अहं शारदा, 15 वर्षाणि गतानि, इदानीमपि आवयोः मध्ये भेदं वक्तुं न शक्नोसि, लज्जाकरं। हस हस, समानवस्त्रधारणं, केशविन्यासम्, आभूषणानि च द्रष्टुमपि एकस्याः द्वितिका एव अन्या, कथमहं जानामि का नन्दिनी का शारदा? आं, मा कुप्यतु, लीलामेव कृतवती। श्वः आरभ्य परीक्षा अस्ति, पठनाय गच्छामि। अस्तु, आगच्छामि। द्वारं न पिहितं नन्दिनी। अम्ब, अद्य शीघ्रमेव विद्यालयं गच्छामि, सार्धसप्तवादने गन्तव्यं। किं कारणं वत्से? दशदिनानन्तरं क्रीडास्पर्धा अस्ति, विस्मृतवती वा? तदर्थं गोष्ठीसदस्यानां मेलनमस्ति। श्वः परीक्षा आरभते किल, न पठनीयं वा? किम् अम्ब, त्वमपि शारदा इव सा अहोरात्रं पठति, तदापि खेलितुं न आगच्छति। उत्थाय पठति, सा भोजनपूर्वं पठति, भोजनानन्तरं पठति, विद्यालयगमनसमये पठति, आगमनसमये पठति, विद्यालये तु पठति एव, गृहमागत्य अपि सा। अस्तु अस्तु, भवत्याः उत्प्रेक्षा अस्तु। इदानीं वद, तव पठनं कथं? मम पठनम्? अहं पठामि, क्रीडामि च, त्वं जानासि। सत्यमेव, स्नात्वा आगच्छामि, अल्पाहारं विद्यालये एव करिष्यामि। ओ अस्तु, रोटिका वा? आम्, तव प्रियखाद्यमेव। बिस्केट् अपि ददामि? अम्ब, तत् शारदायाः प्रियखाद्यं, मम न। ओ, आवां दृष्ट्वा तु संशयः भवति भवत्याः, तथैव अस्ति, किन्तु प्रियखाद्यविषये अपि शङ्का भवति। पूर्वमेव शारदा मम उपहासं कृतवती, इदानीं त्वम् अपि न आरभस। क्रीडासमवस्त्रम्? अम्ब, क्रीडाभ्यासः अस्ति किल, तदर्थमेव। क्षणं तिष्ठ नन्दिनी, छत्रं नय, नूनं वृष्टिः भविष्यति। वृष्टि दृष्टि किमपि न भविष्यति, भविष्यति चेत् सन्तोषेण आर्द्र भविष्यामि। पुनर्दर्शनाय अम्ब, राम राम। शारदे, भोजनाय आगच्छ।
अष्टवादनं विलम्बिता अस्मि अम्ब भोजनाय समयः नास्ति बिस्केट् एव पर्याप्तम् एका तु रोटिका त्वरा करणीया अम्ब समयः नास्ति राम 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 सर्वस्य मितिः अस्ति एका तु सर्वदा क्रीडति अन्या सर्वदा पठति समाने द्रष्टुमेव समानाः किन्तु स्वभावः द्विविधः एतस्मिन् कोलाहले छत्रं दातुमेव विस्मृतवती आगमनसमयं समीचीनं वृष्टिः अपि आरब्धः आगच्छामि आगच्छामि कोऽहं ददातु नीत्या नन्दिनी कुत्र सा वृष्ट्यां नृत्यति गीतं च गायति न जानसि यदा वृष्टिः भवति किमर्थमहं छत्रं नेतुं नेतुं नोक्तवती अहं विस्मृतवती तस्य ओ हा गच्छामि आर्द्रवस्त्रं परिवर्तयामि आगच्छ नन्दिनी आगच्छ नृत्यं कथमासीत् सम्यकम्ब गच्छ आर्द्रवस्त्रं परिवर्त्य शिरोमार्जनमपि कुरु आ श्वः अपि क्रीडाभ्यासः अस्ति अतः श्वः अपि शीघ्रं विद्यालयं गच्छतु अस्तु किञ्चित् समयानन्तरम् अम्ब दृष्टिः समाप्तं किञ्चित् नेरं द्विचक्रिका चलयित्वा आगच्छामि इदानीमेव शारदा पठनाय गता त्वम् आगत्य पठ आम् अम्ब दिने प्रातःकाले क्रीडाभ्यासाय गच्छामि अम्ब नन्दिनी परीक्षा अपि अस्ति सम्यक् लिख आम् अम्ब पुनर्दर्शनाय शारदा न दृष्टा एव दुग्धमपि न पीतम् शारदे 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 सुप्ता वा विलम्बेन निद्रितवती वा अम्ब अतीव क्लान्ता अस्मि किं भोः ओ अव ज्वरः अस्ति ह्यः आर्द्र अभवः किल तदेव कारणम् कदा दिवङ्गतमस्ति सापि चिन्ता मास्तु सा सम्यक् एव ध्यायं ददति अद्य तु परीक्षा अस्ति अम्ब कथं मम एव ज्वरः अस्ति अम्ब कथं चिन्ता मास्तु वत्सि तव आरोग्यं सम्यक् नास्ति कदापि न क्रीडसि न व्यायामं करोषि सम्यक् न खादसि पठनं तु सम्यक् एव करोति किन्तु आरोग्यं विना पठनस्य किं फलम् अन्यस्य किमपि कार्यस्य फलं न लभति ओ एवं वा अद्य आरभ्य अहमपि नन्दिनी एव क्रीडामि च व्यायामं करोमि किन्तु अहं तस्याः सम्यक् पठामि कदापि मा विस्मरन्तु दानेन तुल्यो नितिरस्ति नान्यः सन्तोषतुल्यं सुखमस्ति किं वा विभूषणं शीलसमं कुतोऽस्ति लाभोऽस्ति नारोग्यसमं पृथिव्याम् आरोग्यं महाभाग्यं धन्यवादः आम् सत्यम् आरोग्यं मुख्यम् अस्माकं जीवने धन्यवादा नन्दिनी भगिनी तस्य जननी उषा भगिनी च उत्सवानां विषये भारतस्य पूर्वप्रदेशतः एकं रिपोर्ट् पश्यामः नमो नमः मम नाम वेदश्री अहं कोलकातानगरे निवसामि वयं सर्वे जानीमः यत् कोलकाता पश्चिमबङ्गाले अस्ति पश्चिमबङ्गालः तस्य साहित्य कला गीतं नाटक उत्सवस्य कृते प्रसिद्ध अस्ति अधुना अहं पश्चिमबङ्गालस्य प्रसिद्ध उत्सवः दुर्गापूजा विषये किञ्चित् वक्तुम् इच्छामि दुर्गापूजा शरद् ऋतौ भवति अश्विन् मासस्य शुक्लपक्षे प्रतिपदायाम् अस्य महोत्सवस्य शुभारम्भः भवति वयं सर्वप्रथमं दुर्गा सरस्वती लक्ष्मी कार्तिक गणेशस्य च विशालमूर्तिं रचयामः अनन्तरं विशालपण्डालस्य अपि निर्माणं भवति अस्य महोत्सवस्य प्रारम्भः महालयापूजायाः भवति यस्मिन् दिने वयं सर्वे अस्माकं मृतपूर्वजं भोजनं जलं च अर्पयामः अधुना अहं दुर्गा देव्याः एकं स्वागतबङ्गालीगीतं गातुम् इच्छामि जागो तुमि जागो जागो दुर्गा
जागो दश प्रहरोनु धरिणी अभया शक्ति बलो प्रदायिनी तुमी जागो। तत्पश्चात षष्ठी अत्यंत महत्वपूर्ण दिनम अस्ति। यस्मिन् दिने देव्याः स्वागतम् अत्यंत हर्षेण भवति। सप्तमी अष्टमी नवमी च दिने शास्त्रस्य पारायणं भवति। अष्टम्याः सायंकाले कन्यापूजनं भवति। नवदिनपर्यन्तं सर्वे महिलाः मिलित्वा धुनोचि नृत्यं कुर्वन्ति च पुरुषाः ढाकवादनं कुर्वन्ति। दशमी दिने सर्वे महिलाः मिलित्वा सिदूरखेला क्रीडन्ति। सर्वमहोत्सवेषु दुर्गापूजा महोत्सवः अभीष्टफलदायकः, दैविकः, दैहिकः, भौतिकः, तापहारकः, शत्रुविनाशकः, समृद्धिदायकः, विख्यातः अपि अस्ति। धन्यवादः। धन्यवादाः वेदश्री भगिनी। इदानीं लघु प्रश्नोत्तरी अस्ति, उत्तराणि अन्ते भवति। विद्या भगिनी प्रथमं प्रश्नं पृच्छति। नमो नमः। मम नाम विद्यालक्ष्मी। प्रश्नोत्तरी विभागे सर्वेषां स्वागतम्। प्रथमः प्रश्नः, श्रीकृष्णस्य शङ्खस्य नाम पाञ्चजन्यम्, एवं पञ्चपाण्डवानां शङ्खानां नामानि वदन्ति वा? भवती उत्तरं जानाति वा? आम्। अधुना एकं हास्यालापं पश्यामः। नमो नमः। मम नाम मास्तु, अहं मम नाम न वदामि। सामान्यतः नाम परिचयम् अस्ति, परन्तु मम कृते मम नाम कष्टम् अस्ति। अस्तु, तर्हि अहं वदामि। मम नाम अस्ति द्विज दवे। अहम् इच्छया संस्कृतविद्यार्थी च दुर्भाग्येन अभियन्ता अस्मि। अहं जानामि एतत् श्रुत्वा सर्वेपि अभियन्ता जनाः हसन्ति। मम जन्मतः अद्य पर्यन्तं कोऽपि मम नाम सम्यक् न वक्तुं शक्नोति। सर्वे भिन्न भिन्न भ्रष्ट उच्चारणं कृत्वा मम नाम नष्ट कृतवन्तः। मम नाम द्विजः संस्कृतस्य एक सुन्दर शब्द अस्ति, तस्य अर्थ वयं पश्यामः। द्वि एतत् एकं, द्वे त्रीणि चत्वारि, अत्र द्वे अंक द्वि अभवत्। ज अक्षर आगच्छति जन्मः शब्दतः। द्वे जन्मः द्विजः, अतः द्विजस्य अर्थ अस्ति पुनर्जन्म। एतत् संयोजनं श्रुत्वा एक महोदय मां पृच्छति, ओहो, एतत् भवतः द्वितीयजन्म अस्ति, भवान् पूर्वजन्मे किं कृतवान्? अहम् उक्तवान्, महोदय, पूर्वजन्मे अहं दैत्य आसम् च मूर्खप्रश्नस्य कृते अहं हत्या कृतवान्। एतत् श्रुत्वा स मौन अभवत्। यथा प्रश्नः तथा उत्तरम्। नाम कष्टं च मम उपनामपि कष्टम्। दवे उपनाम श्रुत्वा एक महोदय मां पृच्छति, भवान् औषधविक्रेता अस्ति वा? अरे दवे कुत्र, दवा कुत्र, कः सम्बन्धः अस्ति, अहं न जानामि। एक महोदय उक्तवान्, भवान् द्विज देव अस्ति वा? अहम् उक्तवान्, महोदय, अहं देव, उपदेव, दानव, दैत्य, गंधर्व, यक्ष, कोऽपि हि नास्मि। अद्य पर्यन्तम् अहं चिन्तयामि अहं मनुष्य अस्मि। ईमेल् मध्ये मम उपनाम पठित्वा अन्यदेशीय लोक चिन्तयति दवे डेविड शब्दस्य लघुरूप अस्ति। एकं कविता अस्ति खलु, हेलो हाय मास्तु हरि ओम वदतु, तत्र रेखाद्वयम् अहम् अधिक योजयामि, डेविड डेविड मास्तु दवे दवे वदतु। उपनाम कष्ट ददाति। मम उपनामस्य एक प्रसंगं वदामि। विश्वविद्यालये अहं मम मित्रेण सह सम्भाषणं कृतवान्। अहम् उक्तवान्, एषा समस्या अतीव्रढा, सरल मार्ग व्यर्थ अस्ति, अतः वयं विपरीत मार्गेण गच्छामः। सः उक्तवान्, भवान् सदा सर्वदा विपरीत किमर्थं चिन्तयति? अहम् उक्तवान्, मम उपनाम किम्? सः उक्तवान्, दवे।
अहम् उक्तवान् दवे शब्दस्य विपरीत किम्? सः उक्तवान् दवे दवे शब्दस्य विपरीत अस्ति वेदः। अहम् उक्तवान् सम्यक्। यस्य उपनाम वेदस्य विपरीत अस्ति सः सरलं कथं चिन्तयितुं शक्नोति? एतत् श्रुत्वा स अपि हसितवान्। अतः विश्वविद्यालये अधिक एक नामकरणम् अभवत्, श्रीमान् वेवी, अर्थात् वेदस्य विपरीत। मम विश्वविद्यालये अतिविचित्रशिक्षकाः सन्ति, तस्य एकप्रसङ्गं वदामि। एकवारं मम शिक्षकः मां पृच्छति, द्विजः, भवान् वृक्षारोहणं कर्तुं शक्नोति? अहम् उक्तवान्, महोदय, अहं न शक्नोमि। सः उक्तवान्, भवतः अपेक्षया वानराः श्रेष्ठः। अहम् अतिदुःखी अभवम् च एकसप्ताहस्य कृते सम्यक् वृक्षारोहणस्य अभ्यासं कृतवान्। अहं शिक्षकस्य समीपं गतवान् च उक्तवान्, महोदय, इदानीम् अहं वृक्षारोहणं कर्तुं शक्नोमि। सः उक्तवान्, इदानीं भवतः वानरस्य च मध्ये भेदः कः? अहं स्तब्ध अभवन्। परन्तु एतत् प्रथम प्रसङ्गः नास्ति यत्र अहं निशब्द अभवम्। अहं वसामि मुम्बईनगरे च मुम्बईनगरं भारतस्य विचित्रतम विचित्रनगरम् अस्ति। एकवारं मुम्बईनगरे अहम् एक भिक्षुकं दृष्टवान्। सः अतिदरिद्रः। सः मम समीपम् आगतवान् च उक्तवान्, महोदय, अहं 100 रूप्यकाणि इच्छामि, कृपया ददातु। अहम् उक्तवान्, 100 रूप्यकाणि? 100 रूप्यकाणि किमर्थम्? सः उक्तवान्, अहं काफी पातुम् इच्छामि। अहं चकित अभवम्। अहम् उक्तवान्, महोदय, काफी 50 रूप्यके आगच्छति, भवान् 100 रूप्यकाणि किमर्थम् इच्छति? सः उक्तवान्, महोदय, मम प्रेमिका अपि पातुम् इच्छति। अहम् उक्तवान्, हे दरिद्र मनुष्य, तव समीपे धनं नास्ति परन्तु प्रेमिका अस्ति। सः उक्तवान्, महोदय, क्रमविपरीत अस्ति, प्रेमिका अस्ति अतः अहं निर्धनः अभवम्। एषा अस्ति मम कथा। विचित्रनगरे च विचित्रजनानां मध्ये अहम् अस्मि तव मित्रं द्विज दवे। अग्रे वयं पुनर्मिलामः नूतनकथायाः नवीनरोचकप्रसङ्गेन सह। तावत् पर्यन्तं धन्यवादः, नमो नमः। धन्यवादः द्विजमहोदय। उत्सवानां विषये भारतस्य दक्षिणप्रदेशतः एकं रिपोर्ट् पश्यामः। नमो नमः, मम नाम योगेशः। अहं तमिळ्नाडुराज्यस्य चेन्नैनगरे वसामि। अहं दक्षिणमण्डलस्य वार्ताहरः अस्मि। मम राज्यः मन्दिराणां राज्यः अस्ति। अत्र बहु मन्दिराणि सन्ति। अत्र ऐतिहासिकस्थलानि अपि सन्ति। अत्र चेराः, चोलाः, पाण्ड्याः च शासनम् अकुर्वन्। अत्र विश्वस्य द्वितीयदीर्घतटी अस्ति, तस्य नाम मरीना अस्ति। अहम् अद्य दक्षिणराज्यानाम् उत्सवानां विषये वदामि। प्रथम उत्सवम् ओणम् अस्ति। एतत् उत्सवं केरलाराज्यस्य मुख्य उत्सवम् अस्ति। एतत् उत्सवं मलयालदिनदर्शिकयाः चिङ्गम्मासस्य हस्तनक्षत्र आरभ्य श्रवणनक्षत्रपर्यन्तं जनाः दशदिनेषु निर्वर्तयन्ति। वयं सर्वे वामनावतारस्य कथा जानीमः। ओणम् उत्सवस्य समये महाराजा महाबली तस्य जनाः द्रष्टुम् आगच्छति। एषा धारणया जनाः प्रभुविष्णुं, महाराजा महाबलीं च स्वागतं कर्तुं तासां गृहे पुष्परङ्गोलीं लिखन्ति। अन्तिमदिने जनाः तासां मित्राणि सज्जनाञ्च भोजनाय आह्वयन्ति। भोजनाय सद्याम् अथवा 21 खाद्यपदार्थानि पचन्ति। प्रतिवर्षम् ओणम् उत्सवं बहु कोलाहलेन भवति, परन्तु तस्मिन् वर्षे कोरोना महामारी कारणात् जनाः तासां गृहे एव नमन्ति। अस्तु, अग्रिम उत्सवं पश्यामः। अग्रिम उत्सवं पोङ्गल् अस्ति। पोङ्गल् तमिळ्नाडुराज्यस्य मुख्य उत्सवम् अस्ति। एतत् उत्सवं तैमासस्य आरम्भे अस्ति। एतत् उत्सवं सस्यछेदन उत्सवम् अस्ति। एतत् उत्सवं जनाः 4 दिनेषु निर्वर्तयन्ति।
पोंगल उत्सव प्रकृति धन्यवाद वक्त निर्वर्तयति। प्रथम दिने भोगी उत्सव अस्ति। तद्दिने जनाः वर्णदेवं नमन्ति। तद्दिने जनाः वर्णदेवं तस्मिन् वर्षे बहुवृष्टिं दत्तुं प्रार्थनां कुर्वन्ति। तद्दिने जनाः तासां गृहस्य शुद्धं कुर्वन्ति एवं पुरातन वस्तूनि दाहं कुर्वन्ति। द्वितीयदिने पोंगल उत्सवम् अस्ति। तद्दिने जनाः सूर्यदेवस्य पूजां कुर्वन्ति। तद्दिने नैवेद्यार्थं न्यूतनधान्ये पोंगल भोजनं पचन्ति। तत् नैवेद्यं न्यूतन भण्डे अस्ति। नैवेद्यार्थं इक्षुः हरिद्रां मधुरपोंगल एवं बहवः भोजनानि पचन्ति। तृतीयदिने जनाः धेनुं पूजां कुर्वन्ति। ताः कृषिं कर्तुं सहायता ददति। तस्य कारणात् जनाः धेनुं पूजां कुर्वन्ति। जनाः धेनुं भोजनम् अपि ददति। सा खादति एवं तृप्तिः भवति। अन्तिमदिने जनाः तासां मित्राणि सज्जनाञ्च द्रष्टुं गच्छन्ति। ते सर्वे आनन्देन वदन्ति क्रीडन्ति स्म। श्रावकजनाः तासां ज्येष्ठेभ्यः आशीर्वादं प्राप्नुवन्ति। तस्मिन् वर्षे पोंगल उत्सवं बहु कोलाहलेन अभवत् यतः कोरोना महामारी तस्मिन् समये बहु न्यूनं भवति। सर्वे तासां सज्जनानां गृहं निस्सन्देहेन अगच्छन्। वयं सर्वे अग्रिमपोङ्गल् उत्सवस्य पूर्वं कोरोनायाः अभिभावामः इति अहं प्रार्थनां करोमि। धन्यवादः। नमो नमः। धन्यवादः योगेशः। द्वितीयप्रश्नस्य समयः अस्ति। पश्यामः विद्याभगिनी किं पृच्छति इति। द्वितीयः प्रश्नः, अर्जुनस्य ध्वजे कस्य चिह्नम् आसीत्? प्रश्नं श्रुत्वा भवन्तः सर्वे चिन्तनं कुर्वन्ति वा? किञ्चित् मनोरञ्जनम् अपि भवतु। एकं सरलं मधुरं गीतं शृणुमः। नमो नमः। नमो नमः। सुप्रभातम्। सुप्रभातम्। कथमस्ति? अहं सम्यक् अस्मि। भवतः नाम किम्? मम नाम शौनक्। तव नाम किम्? मम नाम श्रावणी। अद्य कः वासरः? अद्य सोमवासरः। श्वः कः वासरः? श्वः मङ्गलवासरः। वयं गीतं गायामः। आम्, अहं प्रश्नं पृच्छामि। सिद्धः वा? अहं सिद्धः अस्मि। किं करोषि पञ्चवादने? उत्थाय प्रक्षालनं करोम्यहम्। किं करोषि तदनन्तरम्? व्यायामं योगं च आरोग्यार्थम्। किं करोषि षड्वादने? स्नानं पूजां प्रार्थनां चरे। किं करोषि सप्तवादने? स्वादिष्टम् उपाहारं खादाम्यहम्। किं करोषि जनन्या सह? वदामि संस्कृतम् अभ्यासार्थम्। किं करोषि सायंकाले? क्रीडामि धावामि मित्रे सह। किं करोषि संध्याकाले? पठामि नित्येन भगवद्गीता। किं करोषि रात्रिकाले? पश्यामि निद्रायां संस्कृतस्वप्नम्। पश्यामि निद्रायां संस्कृतस्वप्नम्। वदतु संस्कृतम्। जयतु भारतम्। धन्यवादः। अत्युत्तमम्। धन्यवादा शौनकः श्रावणी, तयोः जननी श्रेया भगिनी च। मम बुभुक्षा अस्ति, भवत्या अस्ति वा? आम्, मम अपि अस्ति। तर्हि वयं गायत्री भगिनी पृच्छामः भेल्पुरी निर्मातुम्। नमो नमः। मम नाम गायत्री बाला। अद्य अहं भेल्पुरी पचनविधि दर्शयामि। प्रथमम् आवश्यकपदार्थानि पश्यामः। रक्तफलम्, उल्लीफलम्, धन्यकपर्णम्, नीम्बुफलम्, भृजवाताल भृजकलाय, मरिचूर्णम्,
लवणं बूंदी कृतं शून अन्नम् अस्तु इदानीं रीति पश्यामः प्रथमं एक पात्रे शून अन्नम् रक्तफलकांडानि उल्लूखंडानि च समयोजयतु अनन्तरं लवणं मरीचूर्णं ऋजुवाताल ऋजुकालय च पातयतु अनन्तरं उत्तमरूपेण समयोजयतु अन्ते किञ्चित् बूंदी किञ्चित् घृतं किञ्चित् नींबूरसं च पातयित्वा सम्यक् मिश्रणं कुर्वन्तु घृतं बहु रुचि ददाति अन्ते उपरि किञ्चित् धन्यकपर्णानि स्थापयतु अस्तु बेल्पूरी पाककृति समाप्तः धन्यवादः सम्यक् धन्यवादः गायत्री भगिनी सा ओमान् देशे वसति उत्सवानां विषये भारतस्य पश्चिमप्रदेशतः एकं रिपोर्ट् पश्यामः तुमी विद्या तुमी धर्म तुमी हरि तुमी कर्म त्वं हि प्राणा शरीरे वंदे मातरम् नमो नमः मम नाम सानिया भिंगारकरः अस्मि अहं महाराष्ट्रराज्यस्य वार्ताहर अस्मि महान् राष्ट्र च इह द्वितीयपदस्य कारणेन महाराष्ट्रराज्य प्रचलित स्म महाराष्ट्रराज्यस्य कीर्ति काव्य इतिहास उत्सवः बहु प्रख्यात आसीत् महाराष्ट्रराज्यस्य गुड़ीपाड़वा होलिका रंगपंचमी आदि सर्व उत्सवः वयं सर्वेभ्यः जानीमः किन्तु महाराष्ट्रराज्यस्य बहु प्रख्यात उत्सवः अर्थात् गणेशचतुर्थी इह वर्षे भाद्रपदमासे शुक्लपक्षे द्विविंशति अगस्त दिनांके संपूर्णराज्यमध्ये बहु हर्षेन एवं बहु आनंदेन गणेशस्य आगमन अभवत् ज्ञानदेवता नामः प्रसिद्धः देवता संपूर्णराज्येषु दशदिनेषु अतिथिः आसीत् सर्वत्र गणेशस्य पण्डालं बहु सुन्दरं पुष्पाणि एवं प्रकाशमाला मन्यते आगमन काले सर्व गणेश स्थापना संघटना द्वारे मृदंगवादनेन गणेशस्य स्वागतम अभवत् ततः दिनद्वयात् परं गणेशस्य जननी आगच्छति इह प्राचीन कथा वयं सर्वे जानीमः चतुर्विंशति दिने सर्वत्र गौरी पूजा आसीत् सर्वत्र राज्य मध्ये फलपुष्पाणि आपणम् एवं गणेशस्य प्रियभोजनम् अर्थात् मोदकस्य आपणं सुश्लिष्टम् अभवत् महाराष्ट्रराज्यस्य जलगाव नाशिक सातारा एवं अहमदनगरस्य बहुस्थाने आरोग्यशिबिरस्य आयोजनम् अभवत् ततः अन्यत्र स्थाने विशालपण्डालम् आयोजनम् अभवत् ततः दशदिनानन्तरम् अनन्तचतुर्दशी दिने सर्वे जनाः गणेशस्य विसर्जनम् अभवत् गणेशस्य विसर्जनानन्तरं सर्वे जनाः नियतभाव विस्तारितवान् इह वर्षे वैश्विकमहामारीयाः कारणेन सर्वत्र न बृहत् प्रबन्धव्यवस्था आसीत् किन्तु उत्साह एवं आनन्द च न न्यूनम् अभवत् आन्लैन् कोरोना कारणेन आन्लैन् दर्शनं सर्वत्र उपलब्धः आसीत् कोरोना कारणेन इह वर्षे न बृहत् परम्परा आसीत् न बृहत् इह वर्षे कोरोना कारणेन सर्वत्र राज्यमध्ये न बृहत् प्रबन्धव्यवस्था आसीत् किन्तु अग्रे वर्षे सर्वेभ्यः बहु आनन्देन एवम् अधिकं जल्लोषेण गणेशस्य आगमन भविष्यति इति सर्वेभ्यः चिन्तयामः अग्रे अश्विन् मासे नवरात्रिपर्वः आगमिष्यति ततः अहं चिन्तयामि भारतराष्ट्रमध्ये एवं महाराष्ट्रराज्यस्य सर्वत्र उत्सवः आरोग्यपूर्णम् एवं
उत्साहेन सर्वे जनाः परिवदिष्यन्ति इति अहं चिन्तयामि। धन्यवादः। धन्यवादाः सान्या भगिनी। तृतीयप्रश्नस्य समयः। पश्यामः अद्यतन अन्तिमप्रश्नः सरल वा कठिन वा। तृतीयः प्रश्नः। तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। एतस्मिन् श्लोके भारत इति पदं कस्य कृते सम्बोधितम् अस्ति? धन्यवादाः। इदानीम् एकम् अभिमुखं पश्यामः। आस्ट्रेलिया देशतः लक्ष्मी भगिनी सोफी नामना बालिकायाः अभिमुखं करोति। नमो नमः। मम नाम लक्ष्मीः। मूलतया अहं भारतदेशस्य महाराष्ट्रराज्यतः अस्मि। अहं 20 वर्षेभ्यः आस्ट्रेलिया देशे वसामि। अहं ब्रिस्बेन् नगरस्य समीपे गोल्डकोस्ट् नगरे वसामि। अहं सम्भाषणं संस्कृतवर्गस्य छात्रा अस्मि। अद्य वयम् एकां बालिकां जानीम। सा तु भारतीया नास्ति। सा भारतदेशे अपि न वसति। तस्यै संस्कृतं बहु रोचते। भारतीयसंस्कृती अपि रोचते। नमो नमः भगिनी। नमो नमः। मम नाम सोफी। सम्भाषणसभायां स्वागतं भगिनी। भवती कुत्र वसति? अहम् आस्ट्रेलिया देशे वसामि। कदा आरभ्य भवती संस्कृतं पठति? एतस्मिन् वर्षे माघमासतः अहं संस्कृतं पठामि। भवत्याः नगरे संस्कृतं पठितुं सौकर्यम् अस्ति किम्? आम्, भारतदेशस्य अपेक्षया आस्ट्रेलिया देशे संस्कृतं पठितुम् अधिकसौकर्यं नास्ति। परन्तु अहं वैयक्तिकवर्गं करोमि। संस्कृतभारत्याः संस्कृतं वदतु सम्भाषणवर्गम् अभ्यासवर्गं संस्कृतशिबिरं च कृतवती। इदानीम् अहम् आन्लैन् माध्यमेन IITR इत्यस्य सुभाषितं संस्कृतम् अपि पठामि। बहु सन्तोषः। भवत्याः मातृभाषा का? मम मातृभाषा आङ्ग्लभाषा अस्ति। अस्तु, भवती प्रथमवारं संस्कृतं कुत्र श्रुतवती? संस्कृतं पठितुं किमर्थम् इच्छति? गतवर्षे अक्टोबर् मासे दीपावली उत्सवार्थम् अहं मम भारतीय मित्रस्य गृहं गतवती। तस्मिन् गृहे सर्वे जनाः श्लोकं गीतवन्तः। मनोहरं श्लोकम्। परन्तु अहं श्लोकस्य अर्थं न ज्ञातवती। मम मित्रस्य जननी श्लोकस्य अर्थं विशदीकृतवती। श्लोकस्य अनुपमम् अर्थं श्रुत्वा अहं संस्कृतं पठितुम् इष्टवती। अतः अहं सङ्कल्पं कृतवती श्वः आरभ्य अहं संस्कृतं पठिष्यामि इति। चतुरः सङ्कल्पः। भवती भारतदेशं गतवती किम्? अहं भारतीयसंस्कृतिम् इच्छामि। परन्तु भारतदेशं न गतवती। भारतदेशस्य किं किम् इच्छति?
भारतीय नृत्यं भारतीय संगीतं च इच्छामि। अस्तु, भारत देशे कुत्र कुत्र गन्तुम् इच्छति? भारत देशे हिमालयं कैलाशं देवालयान् दिल्ली महाराष्ट्र वाराणसी मुंबई गोवा ऊटी बैंगलोर चेन्नई केरला कन्याकुमारी च गन्तुम् इच्छामि। ओहो, अहमपि एतानि सर्वाणि स्थलानि न दृष्टवती। अस्तु महोदये, संभाषणेन अति संतोषम् अनुभवामि, धन्यवादः। अहमपि चिन्तयामि भवत्या सह संभाषणं कृत्वा सर्वे बहु आनन्दम् अनुभवति। धन्यवादः भगिनी, पुनर्मिलामः। धन्यवादाः लक्ष्मी भगिनी, सोफी भगिनी च। उत्सवानां विषये भारतस्य उत्तर प्रदेशतः एकं रिपोर्ट पश्यामः। सर्वेभ्यः नमो नमः। मम नाम माधुरी अस्ति। अहं राजस्थानतः अस्मि। अहं सूर्यनगरीरूपेण प्रसिद्धं जोधपुरनगरस्य फलोदी ग्रामे निवसामि। राजस्थानं वीराणां वीराङ्गनानां च भूमिः अस्ति। अत्र विविधानि ऐतिहासिकस्थलानि पर्वाणि च अस्मभ्यं गौरवशाली इतिहासस्य परिचयं कारयन्ति। इदानीम् अहं राजस्थानस्य पर्वाणि विषये वदामि। वयं सर्वे जानीमः राजस्थाने द्वादश मासे विभिन्न पर्वाणि प्रचलन्ति। अहं चिन्तयामि गणेशचतुर्थी अत्र विगतम्। आम्, वयं सर्वे जानीमः गणेशमहोदयः अस्मान् रक्षति, सः अस्माकं दुःखं हरिष्यति, शने शने सर्व मंगलं भविष्यति। वयं सर्वदा आनंदेन तस्य स्वागतं कुर्मः, गृहे स्थापयामः। इदानीं नवरात्रि पर्वः अपि आगच्छति। नवरात्रि पर्वे वयं नवदिने देवी देव्या पूजां कुर्मः। सत्यं खलु? वयं सर्वे जानीमः यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवता। अत्र महिलाः उपवासम् अपि कुर्वन्ति। नवरात्रि पर्वे जनाः नूतनं कार्यम् आरब्धं कुर्वन्ति, यथा नूतनं गृहनिर्माणं। अहं चिन्तयामि, अहमेकं वाक्यं स्मरामि। वाक्यमस्ति, यत् अहं जीवामि अहम् आशांसे। इत्युक्ते अहं सर्वदा आशां स्थापयामि मम हृदये, यत् शने शने सर्वमङ्गलं भविष्यति। सर्वमङ्गलं भविष्यति, तर्हि वयं पुनः मिलित्वा सर्वे पर्वाणि मिलित्वा आनन्देन समापयामः। धन्यवादः। वदतु संस्कृतं। जयतु भारतम्। धन्यवादः माधुरी भगिनी। वयं सर्वे प्रतीक्षां कुर्मः उत्तराणि कानि इति। इदानीं विद्या भगिनी उत्तराणि वदति। इदानीं उत्तराणि वदामि। प्रथमप्रश्नस्य उत्तरं पञ्चपाण्डवानां शङ्खानां नामानि। युधिष्ठिरस्य शङ्खस्य नाम अनन्तविजयम्। भीमस्य शङ्खस्य नाम पौण्ड्रम्। अर्जुनस्य शङ्खस्य नाम देवदत्तम्। नकुलस्य शङ्खस्य नाम सुघोषम्। सहदेवस्य शङ्खस्य नाम मणिपुष्पकम् इति। द्वितीयप्रश्नस्य उत्तरम् अर्जुनस्य ध्वजे हनुमतः चिह्नम् आसीत्। तृतीयप्रश्नस्य उत्तरम् श्लोके भारत इति पदं धृतराष्ट्रस्य कृते सम्बोधितम् अस्ति। धन्यवादः। धन्यवादः विद्या भगिनी।
अहम न वदामि कति उत्तराणि अहम पूर्वं ज्ञातवती इति। अग्रे ह्रस्व हास्य कालिका त्रयं पश्यामः। भवान् षण्मासपर्यन्तं बहिः मा खादतु, किमपि न खादतु। अस्तु, अहं बहिः न खादामि, अहं गृहम् आनीय एव खादिष्यामि। किं भो हरीश, मोदकम् इच्छति वा? न। पर्चिकं? नैव नैव। चित्रान्नं? नैव। किं खादितुम् इच्छसि? भवान् अपि भवतः पिता इव ताडनमेव इच्छति। हरीशः, अस्तु माता, तव जीवने चरवाण्यं विना अन्यं कोऽपि आवश्यकं नास्ति वा? आवश्यकं पश्यतु। पुस्तकं वा? धन्यवादः हरीश महोदय, तस्य जननी स्वर्णलता भगिनी च। अद्यतन संस्कृत सभायां बहवः कार्यक्रमाः आसन्। केचन कार्यक्रमाः भारत बहिः कृताः, अन्य कार्यक्रमाः भारत कृताः। इदानीम् अस्माकम् अन्तिम कार्यक्रमः अस्ति। एतस्मिन् कार्यक्रमे भागं स्वीकुर्वन्ति मुंबई नगरात् गायत्री महोदय, तस्य पौत्रः त्रिलोकः, पौत्री तारा च। कार्यक्रमे एकं पांचालिका प्रदर्शनम् अपि अस्ति, यत् अमेरिका देशतः तस्य पुत्री रम्या भगिनी, पौत्री नेत्रा च मिलित्वा कृतवत्या। पश्यन्तु, आनन्दम् अनुभूयन्तु, पुनर्मिलामः। सर्वेभ्यः धन्यवादः, उत्सवानां शुभाशयाः, पुनर्मिलामः। न सा सभा यत्र न सन्ति वृद्धाः, वृद्धानते येन वदन्ति धर्मं, नासौ धर्मो यत्र यत्र न सत्यमस्ति, न तत् सत्यं यत् छलेनानुविद्धम्। अत्र कः आगच्छति? आगच्छतु आगच्छतु। कथां शृणोति वा? संख्यागीतम्। अस्तु, अहं गायामि, तदनन्तरम् अनुगायन्तु। अस्तु अस्तु अस्तु। एकं द्वे त्रीणि, एकं द्वे त्रीणि, चत्वारि पञ्च षट्, चत्वारि पञ्च षट्, सप्त अष्ट नव, सप्त अष्ट नव, दश दश। इदानीं कथां श्रोतुम् इच्छति वा? आम् आम्। श्रोतुम् इच्छति वा? द्रष्टुम् इच्छति वा? द्रष्टुम् द्रष्टुम्। भवतः पितृभगिनी एकं पाञ्चालिकादर्शनं कृतवती जानाति वा? एतां कथां पञ्चतन्त्रतः अस्ति। कथायाः नाम अस्ति मूढः कः पण्डितः कः। मूढः इत्युक्ते यः स्वस्य बुद्धेः उपयोगं न करोति, किमपि सम्यक् न जानाति, सम्यक् कार्यं न करोति। पण्डितः इत्युक्ते यः सर्वान् विषयान् सम्यक् जानाति। एतस्यां कथायां वयं मिलित्वा पश्यामः, आगच्छन्तु। एकस्मिन् ग्रामे चत्वारः ब्राह्मणाः आसन्। त्रयः तु बुद्धिमन्तः, सर्वदा शास्त्राणां विषये चिन्तनं कुर्वन्ति स्म, परन्तु चतुर्थाय तु शास्त्राणि न रोचते। सः प्रतिदिनं वृक्षस्य शाखायाम् उपविश्य गीतं गायति स्म। सरलभाषा संस्कृतं, सरसभाषा संस्कृतं। अतः
त्रयः ब्राह्मणाः तस्य परिहासं कुर्वन्ति स्म। एकदा वयं पण्डिताः नगरं गच्छामः, तत्र अस्माकं पाण्डित्यं प्रदर्श्य धनं सम्पादयिष्यामः। आ, उत्तमः विचारः, परन्तु तं मूर्खं न नयामः। तं दृष्ट्वा कोऽपि अस्माकं वचनं न शृणोति। सत्यं, परन्तु अत्र सः एकाकी कथं वसति? सः मूर्खः परन्तु बलवान्, अस्माकं वस्तूनि नेतुं शक्नोति। सः सेवकः एव भवतु। आम्, उत्तमम्, उत्तमविचारः। चत्वारः ब्राह्मणाः ग्रामतः नगरं प्रति गतवन्तः। मार्गे वनम् आसीत्, तत्र ओ, एतत् किम्? कस्य आस्थिः सन्ति? व्याघ्रस्य आस्थिः इति मन्ये। तूष्णीं, भवान् किमपि न जानाति। किं भोः, अस्माकं पाण्डित्यस्य परीक्षां कुर्मः किम्? अहम् एतस्मै जन्तवे आकारं दातुं शक्नोमि। ॐ, सम्यक्, अहं तस्मै चर्मं दास्यामि। ॐ, हा, बहु सम्यक्, परन्तु मां पश्यतु, अहं तं जीवन्तं करिष्यामि। मा करोतु, मा करोतु, एषः व्याघ्रः। तूष्णीं, सर्वदा मूढतया एव वदति। अस्तु, अहं वृक्षम् आरोहयामि। गच्छतु, तत्रैव तिष्ठतु, मम पाण्डित्यं पश्यतु। एतस्याः कथायाः वयं किं पठितवन्तः? परोपदेशसमये सर्व एव हि पण्डिताः, स्वानुष्ठानसमये मुनयोऽपि न पण्डिताः।